वर्षाय च नमो वर्षाय च वर्षाय च नमो मेघ्याय बुद्धिभ्याय च नमैभ्याय च रथ्याय च नमो भाग्याग्रेभ्याय च नमो विवाहसत्याय च वास्तवाय च। ॐ हरोम् ॐ हरोम् हर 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 नमः सोमाय च रुद्राय च नमः सान्द्राय च अरुणाय च नमः शङ्गाय पशुपतये च नमो उग्राय च भीमाय च नमः ग्रैवराशदौरेवदाय च नमो हंसे च हमीयसे च नमः हराय नमः सुन्दरे समयावे च नमः शङ्कराय समयस्कराय च नमः शिवाय च शिवकराय च। ॐ नमः श्रीयक्षाय रघोर्याय च नमः कार्याय च कार्याय च नमः गणाय चोच्चरणाय च नमः साध्याय च लाभ्याय च नमः सत्याय च मेन्याय च नमः कक्ष्याय प्रवास्याय च नमैरण्याय प्रपत्याय च नमः सुन्दराय शक्तयाय च नमः कवग्ने च पुलस्तये च नमः घोष्याय च वृक्षाय च नमः कल्प्याय च केक्षाय च नमः काख्याय च नमो गजाय वेद्याय च नमः पादं भव्याय सत्याय च असत्याय च हृत्याय च नमो लोक्याय च लक्ष्याय च नमो जलोज्ञाय च नमः पद्माय बन्धसत्याय च नमः भद्रमाणाय च विघ्नवे च नमः क्षुद्रेय मुक्रेय देवाहाग्निवये प्राणवाक्षीणकेभ्यो प्राणवाक्षीणकेभ्यो नमानि हरेभ्यो नमानि वक्तेभ्यः ग्रामेऽं दशपदे निर्लोहिता येषां पुरुषाणां।